अमृतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवमातारम् अवानुचानवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवशोधनात्तात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादिव्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगतं तत्त्वो जायते सर्वं जगतं तत्त्वतिष्ठति सर्वं जगतं त्वयि निर्विशति सर्वं जगतं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणाधिं पूर्वमुच्चार्यं गणाधितदन्तरम् अनुस्वारपदः अर्धेन्दुरशिवं तारेण रुद्रम् एकत्वमनुस्वरूपं प्रकारो पूर्वरूपम् अकारो अनन्तरूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादसन्धानं श्रीवासन्ति श्रेष्ठा गणेशविद्या गणपति विनिष्ठुगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं शशारणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शुक्लकर्णकं रक्तवाससं रक्तमालान्विताङ्गं रक्तशुक्ले सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सुष्ठुतो प्रकृते पुरुषात्मन् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः गणपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नाय शिवसमाय श्रीधरमूर्तये नमो नमः एकदन्तमरोगिशोभिते सर्वभूताय कल्पते सर्वविघ्नोपशान्तये सर्वमङ्गलमाङ्गल्ये सफलमङ्गलमाङ्गल्ये सायं योस्तुतं पापं नाशयति प्रातर्हियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुज्यानो अपापो भवति सर्वत्राधियानो पवित्रो भवति धर्मार्थकाममोक्षं च विन्दति यो यदि मोहासति सपापिया नमोति सहस्रावनायं तं महिते तं तमे साधये अनेन गणपतिः विशिष्यति स्वाग्नि भवति चतुर्धा मनस्सं जपति त्रयोधावान् भवति श्रीचक्रवर्णमाख्यं ब्रह्ममायां विद्यार्थं वेति तदास्मेति यो ध्रुवान् प्रेरयति स वैश्रवणो ममो भवति यो राजयति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं वाप्नोति यस्याच्युतविजयति स सर्वलोकेषु सर्वलोके अष्टो ब्राह्मणान् सम्यग्राहित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधो वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति सर्वविद्भवति यत् एवं वेद इत्युक्तं ॐ नो भुनक्तु सह वीर्यं करवावहै तेजस्विनामस्तु मा विद्यावहै ओम शांति शांति शांति।